श्रीषष्ठीदेवी स्तोत्रम् ध्यानम् श्रीमन्मातरमम्बिकां विधिमनोजातां सदाभीष्टदां स्कन्देष्टां च जगत्प्रसूं विजयतां सत्पुत्रसौभाग्यदां सद्रत्नाभरणान्वितां सकरुणां शुभ्रां शुभां सुप्रभां षष्ठांशां प्रकृते परं भगवतीं श्रीदेवसेनां भजे। षष्ठांशां प्रकृते शुद्धां सुप्रतिष्ठां च सुव्रतां सुपुत्रदां च शुभदां दयारूपां जगत्प्रसूं श्वेतचम्पकवर्णाभां रक्तभूषणभूषितां पवित्ररूपां परमं देवसेना परां भजे। नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः। शुभायै देवसेनायै षष्ठीदेव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः। सृष्ट्यै षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः। सारायै शारदायै च परादेव्यै नमो नमः। बालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदायै च कर्मणां प्रत्यक्षायै सर्वभक्तानां षष्ठीदेव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधवर्जितायै षष्ठीदेव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी मानं देहि जयं देहि द्विषो जयि मगेश्वरी धर्मं देहि यशो देहि षष्ठीदेवी नमो नमः। देहि भूमिं प्रजां देहि विद्यां देहि सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः। इति देवीं च संस्तुत्य लभेत् पुत्रप्रियं व्रतम् यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः। षष्ठीस्तोत्रमिदं ब्रह्माण्यः शृणोति तु वत्सरम् अपुत्रो लभते पुत्रं वरं सुचिरजीवनम् वर्षमेकं च या भक्त्या संस्तुत्येदं शृणोति च सर्वपात्पात्विनुर्मुक्तो महावन्द्या प्रसूयति। वीरं पुत्रं च गुणिनं विद्यावन्तं यशस्विनम् सुचिरायुष्यवन्तं च सूते देवी प्रसादतः। काकवन्द्या च या नारी मृतवत्सा च या भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति चेत् मासेन मुच्यते रोगान् षष्ठीदेवी प्रसादतः। जय देवी जगन्मातः जगदानन्दकारिणी प्रसीद मम कल्याणी नमस्ते षष्ठीदेवते। इति श्रीषष्ठीदेवी स्तोत्रं सम्पूर्णम्।